शृण्वन्नोतिभिः सीदसादनम् नो देवी सरस्वती वाजेभिर्वाजिनीवती वीणापवित्र्यवतो श्रीगुरुभ्यो नमः हरिः ओम् कामासाध्येभ्यः कामेभ्य पुत्रान् कामासाध्येभ्यो देवेभ्यः देवेभ्यो ब्रह्मोदनमपचत् ब्रह्मोदनमिति ब्रह्मा तस्यै शेषणमदतुः शेषणमित्यतो शेषणमदस्तत् सारेतः तस्यै चत्वारः आदित्याः अजायन्त सा द्वितीयमपचत् सामन्यतोच्छेषणान्मे शेषणादित्युतो शेषणाग्रे प्राशिष्यामि प्राशिष्यामि गृह्णाति पशवः
परिश्रुत्येति परिश्रुत्य
वैश्वदेवः वैश्वदेवः कलशः कलशः सविता सवानामीशे ईशे यत् चन्द्रमात्रेण वैश्वदेवं कलशात् कलशात् गृह्णाति प्रसोद एव एवास्मै प्रजनयति सोमे सोममभिगृह्णाति प्रतिष्ठानः सोमे सोममभिगृह्णाति प्रतिष्ठित्या एतस्मिन् वै अविग्रहे मनुष्येभ्यो देवेभ्यः क्रियते सुशर्मा सुशर्मेति सुशर्मा प्रजापति
विद्यदाय अभिपापात् उपस्थितरं वदन्ति श्रीनादिमिति पात्नी वदन्ति वज्रेण वशे बृहस्पति Jagate
यदिदग्नं रुध्य प्रवर्तयति गदा यदा हि अग्नः ओरुर्भवति यथा मुने भवतः अथ रेतः सिच्यतेऽथ प्रजायन्ते शीर्षकपालमुद शीर्षकपालमिति शीर्षा कपालोऽब्जत्सः कलशो भवतः तस्मात् सोमः समस्रवत् हार्योजनः योजनो भवतः हार्योजन इति हार्योजनः सज्जुहभानि जुहवाणी मा हौषा हौषा मिति आञ्जलयद होष्यामि होष्याम्यामि होष्यामि यद न होष्यामि होष्यामि यज्ञवेशसं यज्ञवेषदङ्गरिष्यामि यज्ञवेशसमिति यज्ञावेशसं करिष्यामि समर्थयत होतुको सः अग्निरब्रवीत् न मयि आमगो होष्यसि
वसवः वेदिरुच्युत्तरा वसवो वेदिः हारियोधने आर्योजने पशुषो हारियोधनेरिति हारियोधने योजनेष्वेव पशोप्रति स्थापयन्ति स्थापयन्तीति स्थापयन्ति ग्रहाणु वै ग्रहाणो प्रजाः पशवः प्रजायति प्राजाः प्रजायन्ते गायन्तो वायुष्मन्दर्यामो स्वन्तर्यामावधावयः स्मन्दर्यामाविद्युवागुंसो अन्तर्यामो शुक्रामन्थिनो यावय इत्यजा अवयः मन्थिनो पुरुषाः मन्थिनाविति शुक्रा मन्थिनो ऋतुग्रहा नेकशफा नित्यृतो ग्रहा नेकशफा आदित्यग्रह एकशपा इत्येका सपा आदित्यग्रहं गावः आदित्यग्रहमित्यादित्याग्रह आदित्यग्रहः आदित्यग्रहो भूयिष्ठाभिः आदित्यग्रह इत्यादित्याग्रहः भूयिष्ठाभिर्ऋग्भिः ऋग्भिरित्यर्गोभिः तस्मात् जावः पशूनां पशूनां भूयिष्ठाः यत्रिः स्वागोषगो हस्तेन हस्तेन विगृह्णाति गृह्णातीति विगृह्णाति पौत्रीण अजाजनयति अजावयः भूयसी पिता वाहेशः जयाग्रयणः पुत्रः कलशः जयाग्रयणः वदस्ये कलशात् जयाग्रह्णीयात् पिता पुत्रं चितः वधावति तादृक् जयति परान
लोकः यानि पुनः प्रयुज्यन्ते प्रयुज्यन्तमिमं प्रयुज्यन्त इति प्रायुज्यन्ते इममेव तैर्लोकमभिजयति पुनः पुनः पुनरिव पुनरिति पुनः याहि अयं लोकः ज्ञाने ज्ञानि पात्राणि पात्राणि युज्यन्ते नान्यानि यानि पराचीनानि प्राचीनानि प्रयुज्यन्ते परमेतानि युज्यन्त इति प्रायुज्यन्ते नान्यनो औषधयः परा भवन्ति यानि यानि पुनः प्रयुज्यन्ते प्रयुज्यन्ते तानि युज्यन्ते इति प्रायुज्यन्ते औषधयः औषधयः पुनः भवन्ति अन्यानि पात्राणि पात्राणि युज्यन्ते युज्यन्ते नान्यानि अन्यानि यानि यानि प्राचीनानि प्राचीनानि प्रयुज्यन्ते युज्यन्ते तानि युज्यन्ते इति प्रायुज्यन्ते आरण्याः पशवः अरण्यमपारयन्ति यानि पुनः प्रयुज्यन्ते युज्यन्ते तानि युज्यन्त इति प्रायुज्यन्ते तान्यनो ग्राम्याः ग्राम्याः पशवः ग्रामं ग्राममुपावयन्ति पावयन्ति यः अवयन्ते वैग्रहाणाः निदानं वेद निदानवान् निदानवानिति निदानवान् आज्यमिति दुःखं तत् वैग्रहाणाः निदानं यत् तदुपागुंसु तदुष्विद्युपागुंसु तदुपागुष्वन्तर्यामयो उपागुष्वन्तर्यामयोरित्युपागुंसु अन्तर्यामयो एतद्वै ग्रहाणान् निदानं निदानमिति निदानम् एवं वेद निदानवान् भवति भवति यः वैग्रहाणाः निधनं वेद प्रजया प्रजयेति प्राजया वधुभिरिति वधूभिः जायते स्थानेभिः अन्ये ग्रहाः अन्यैतद् वैग्रहाणाः निधनयः एवं वेद प्रजया प्रजयेति प्राजया वधुभिरिति वधूभिः जायत इन्द्रः तस्थस्वाममभीषः पिबते विश्वमुवे आच्छत्सः आत्मन्नारमणमित्यारमणः एताननुसवनं पुरोडाशनमित्यनो सवनम् अवश्यत्ता निरवपतो आत्मन्नारमणमकुरुता अकुरुत तस्मात् अनुसवनं पुरोडाशानिः उद्यन्ते तस्मात् अनुसवनं पुरोडाश
विश्ववेदः भगवद्विदे आहुतः वै विश्ववेदाः विश्ववेदाय विश्ववेदाः दक्षिणावे भजति तेन देवैना विभजते एतत्ते अग्ने राधः ऐते सोमच्युतमिते इत्याह सोमच्युतगुणे यस्य राधः ऐते तत् यस्य पथा नयते आसान्ते यस्य पथा एता चन्द्रदक्षिणागते इत्याह सत्यं वै ऋतयो सत्येन देवैना ऋतेन वे भवति यज्ञस्य अधासुरिता नयन्ते ऋते आहयज्ञस्य एताः अधायन्ते यद्दक्षिणाः ब्राह्मणमध्याध्यासमृषम् आरुषेयमिते आहैषः वै ब्राह्मणः ऋषिरारुषेयः यस्य श्रुवा आहवे सुवः यन्तरिक्षम् इत्याह सुवर्गमेव देवैन लोकं गमयते यतस्म सदस्यै इत्याह तस्मादास्मद्दात्रा अस्मद्दात्रा देवत्रा देवत्रा गच्छत गच्छत मधुमते मधुमतेरज मधुमते मदातारमिति प्रदाता यः प्रदातारः मदातारमिति प्रदातारः अस्मानमुत्रा मधुमतेरा आविशत इति वामा एतदाः हिरण्यं ददाति ज्योतिर्वै हिरण्यं ज्योतिः देव पुरस्तात् सत्ये सुवर्गस्य स्वर्गस्येति सुभागस्य अनुख्यात्याग्निधे अग्निधे ददाति ददात्यग्निमुखानित्यग्निमुखानि ऋतोऽयं प्रीणाति ब्रह्मणे ददाति वधूत्यैहोत्रे होत्रे ददाति आत्मा वै यज्ञस्य यद्भवता आत्मानमेव यज्ञस्य दक्षिणाभिः समर्थयते समिष्टयजो मोषितो होति यज्ञस्य समिष्टय्यत् यद्वै यज्ञस्य क्रोणं यद्विरिष्टं विरिष्टमिति वै विष्टम् अत्येति यत् यन्ना अत्येति यत् जगति करोति करोति इत्येति करोति नापि करोति तत् हेमतै श्रीनाथि च नमः वै पुरुषे पुरुषेण यज्ञः यतो यावानेव यज्ञस्तं श्रीनाथि षट् ऋग्मयाणि जुहोति षड्वै ऋतुमरुतो देव प्रीणाति प्रीणयतो इमे लोकानि मा देवलोकान् प्रीणाति यज्ञं गच्छ यज्ञपतिं गच्छ गच्छेति यज्ञपतिमिति यज्ञापति एवं गमयते स्वाहायोनि गच्छेति
स्पृश्य स्पृश्यमेव स्पृश्यमित्युपा स्पृश्य एव पशुमा पशुमान् भवति भवति न एनं वरुणः जगप्रजयुतः जगप्रजयुतः
विदो वदं विनोदे विनोदि यज्ञस्य Saraswata